साध्यं त्रिवर्त्य संयुक्तं महिनिना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः भक्तादीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकाद्घोरा दिव्यज्योतिर्नमोऽस्तु ते स्थापितदीपं सन्दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं निवेदयामि అమ్మ ఆ పండ్లు ఒకరికొకరు తీసుకోండి మీ దగ్గర ఉన్న అమ్మవారికి నివేదన చేసుకోండి అందరూ కూడా అమ్మవారికి జీవించాలమ్మా వచ్చినాయమ్మ అందరికి उपानाय स्वाहं ज्ञानाय स्वाहं दानाय स्वाहं समानाय स्वाहा ब्रह्मणे नमः श्री ललिता परमेश्वरी देवतायै नमः फलनैवेद्यं समर्पयामि मध्ये मध्ये उदकपानीयं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि पादप्रक्षालनं समर्पयामि करोक्तिवर्धनार्थे चन्दनं समर्पयामि मुखवासार्थे ताम्बूलं समर्पयामि पूगी फलेश्च कर्पूरेर्नागवल्लीधरेर्युतं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलं समर्पयामि हिरण्यमुद्रदक्षिण ఒకసారి అక్షంతలు వేయండి అందరూ కూడా కుంకుమ వేయండి हिरण्यमुद्रदक्षिणार्थे कुङ्कुमान् समर्पयामि मङ्गलनीराजनदीपं